जय हो। भीम मी विजय निलंगेकर सम्यक न्यूज लाईव्हच्या या विशेष बातमीपत्रामध्ये आपलं स्वागत करतो पाहूयात आजच्या सम्यक घडामोडी દૂધ કો જન્મ દેગે ीरसङ्घातकायस्य किरस कादिनो केशमसूकिना नीलतानि रस्यो नीलवर्णानि चरन्ति अनन्तकाल बोधके त्व संघातकाय स किरस कादिनो च पितो च वद चरन्तिकालभोदके संय सिरसदादिनो मसलो हेताग्ना रथानेरसि रथवर्णानि चरन्ति अनन्तकालभोदके त्वजिरसङ्गातकाय स अगिरसदादिनो अटदन्ते अखिला शेतकाने रसितवनानि चरन्ते अनन्तकालभूतके त्वजीरसङ्गातकाय स अग्निरसदादिनो के सन्देशासरे रसन नानाकानि रस्यो प्रबरसा निचरन्ति अनन्तकालभूदते त्वकिरसन्वादकायस्य अकिरसदादिनो एवं सफे रसये निचरन्ति दिशे दिश अनन्तोद उदच्च अवमनो न वाचा काया वाचित्तेन अकिरसा नाम समेक न्यूज लाइव बीना यूट्यूब वर सब्सक्राइब करा